ಶ್ರೀಕೃಷ್ಣ ಗೋವಿಂದ ಹರೇ ಮುರಾರೆ ಶ್ರೀನಾಥ ವಾಸುದೇವ ಶ್ರೀ ಕೃಷ್ಣಾಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಓಂ ಶ್ರೀ ಕೃಷ್ಣಾಯ ನಮಃ ಓಂ ಕಮಲಾನಾಥಾಯ ನಮಃ ಓಂ ವಾಸುದೇವಾಯ ನಮಃ ಓಂ ಸನಾತನಾಯ ನಮಃ ॐ वसुदेवात्मजाय नमः ॐ पुण्याय नमः ॐ लीलामानुषविग्रहाय नमः ॐ श्रीवत्सकौस्तुभाय नमः ॐ यशोदावत्सलाय नमः ॐ हरये नमः ॐ चतुर्भुजात्तचक्रासिगधाशङ्कद्युधायुधाय नमः ॐ देवकीनन्दनाय नमः ॐ श्रीशाय नमः ॐ नन्दगोपप्रियात्मजाय नमः ॐ यमुनावेगसंहारिणे नमः ॐ बलभद्रप्रियानुजाय नमः ॐ पूतनाजीवितापहराय नमः ॐ शकटासुरभञ्जनाय नमः ॐ नन्दवव्रजजनानन्दिने नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ नवनीतविलिप्ताङ्गाय नमः ॐ नवनीतवरहाय नमः ॐ अनघाय नमः ॐ नवनीतवराहाय नमः ॐ मुचकुन्दप्रसादकाय नमः ॐ ॐस्त्रिसहस्रेशाय नमः ॐ त्रिभङ्गिने नमः मधुराकृतये नमः ॐ शुकवागमृताब्धये नमः ॐ गोविन्दाय नमः ॐ योगिनां पतये नमः ॐ वत्सवाटचराय नमः ॐ अनन्ताय नमः ॐ धेनुकासुरभञ्जनाय नमः ॐ तृणीकृततृणावर्ताय नमः यमळार्जुनभञ्जनाय नमः ॐ उत्तालतालभेत्रे नमः ॐ गोपगोपीश्वराय नमः ॐ योगिने नमः ॐ कोटिसूर्यसमप्रभाय नमः ॐ इलापतये नमः ॐ परम् ज्योतिषे नमः ॐ यादवेन्द्राय नमः ॐ यदूद्वहाय नमः ॐ लिने नमः ॐ पीतवासिने नमः ॐ पारिजातापहारकाय नमः ॐ गोवर्धनाचलोद्धत्रे नमः ॐ गोपालाय नमः ॐ सर्वपालकाय नमः ॐ अजाय नमः ॐ नमःञ्जनाय नमः ॐ कामजनकाय नमः ॐ कञ्जलोचनाय नमः ॐ मधुघ्ने नमः ॐ मधुरानाथाय नमः ॐ द्वारकानाथाय नमः ॐ बलिने नमः ॐ वृन्दावनान्तसञ्चारिणे नमः ॐ तुलसीदामभूषणाय नमः ॐ श्यमन्तकमणिहत्रे नमः ॐ नरनारायणात्मकाय नमः ॐ कुब्जकृष्णाम्भरधराय नमः ॐ मायिने नमः ॐ परमपुरुषाय नमः ॐ मुष्टिकासुरचानूरमल्लयुद्धविशारदाय नमः संसारवैरिणे नमः ॐ कंसार्ये नमः ॐ मुरार्ये नमः ॐ नरकान्ताय नमः ॐ अनादिब्रह्मचारिणे नमः ॐ कृष्णाव्यसनकर्षकाय नमः ॐ शिशुपालशिरच्छेत्रे नमः ॐ दुर्योधनकुलान्तकाय नमः ॐ विदुराक्रूरवरदाय नमः ॐ विश्वरूपप्रदर्शकाय नमः ॐ सत्यवाचे नमः ॐ सत्यसङ्कल्पाय नमः ॐ सत्यभामरताय नमः ॐ जयिने नमः ॐ सुभद्रापूर्वपूजाय नमः ॐ जिष्णवे नमः ॐ भीष्ममुक्तिप्रदायकाय नमः ॐ जगद्गुरवे नमः ॐ जगन्नाथाय नमः ॐ वेणुनादविशारदाय नमः ॐ वृषभासुरविध्वंसिने नमः ॐ णासुरकरान्तकाय नमः ॐ युधिष्ठिरप्रतिष्ठात्रे नमः ॐ बर्हिबर्हावसन्तकाय नमः ॐ पार्थसारथये नमः ॐ अव्यक्ताय नमः ॐ गीतामृतमहोदधये नमः ॐ काळीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजाय नमः ॐ दामोदराय नमः ॐ यज्ञभोक्त्रे नमः ॐ दानवेन्द्रविनाशकाय नमः ॐ नारायणाय नमः ॐ परब्रह्मणे नमः ॐ पन्नगाषणवाहनाय नमः ॐ जलक्रीडासमासक्तगोपीवस्त्रापहारकाय नमः पुण्यश्लोकाय नमः पादाय नमः ॐ वेदवेद्याय नमः ॐ दयानिधये नमः ॐ सर्वतीर्थात्मकाय नमः ॐ सर्वग्रहरूपिणे नमः ॐ परात्पराय नमः इति श्रीकृष्णाष्टोत्तरशतनामाव सम्पूर्णम् कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं कुवलयं कण्ठे च मुक्तावळी परिवेष्टितो विजयते गोपाल चूडामणि